अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः गुरवे नमः गुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः गुरवे नमः गुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री तुम्हारे धर्म और नाम तुम्हारी तुम्हारे धर्म और नाम तुम्हारी लोग मुखे धर्म और महिमा वही खरी तुम्हारी धर्म और नाम
너무 길었구나. 됐다. 아직 한때. 너야, 이런 일도 기쁘고. 이런 너희들 미션아니고 활동을 좋아해 홍세로 들려가지고 미를 보여야지 따라붙더라 이런 거 가지고 가!